विश्वेशं माधवं दुंडिं दंडपाणिं च भैरवं वंदे काशीं गुहां गंगां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गंगोर्मि संगति शुभैः परिभूषितोऽब्जैः श्रीदुंडि भैरव मुखैः सहितार्णपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुनान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वाराणसीस्थित गजानन दुंडिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दि गणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणी कुण्डलैककणिका विष्णोत्तपो दीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवभिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारिशिराश्चारी पापहारी पुनातु मां विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्छादिनागच्छवी श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिल गुरु देयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगगतः कुरु सुप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्ध्या सृष्टिस्थितिप्रलयकारकदेवदेवा वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम्।
श्री विश्वनाथ भवभंजन दिव्य भावा गंगाधरा प्रमथ वंदित सुंदरांगा नागेन्द्रहार नत भक्त भयापहारा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ तव पादयुगम नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसी पुरपते कुरु सुप्रभातम् काशी निवास मुनि सेवित पाद पद्मा गंगा जलौघ परिषिक्त जटाकलाप अस्याखिलस्य जगतः न चराचरस्य वाराणसी पुरपते कुरु सुप्रभातम् गंगाधराद्रितनया प्रिय शांतमूर्ते वेदांत वेद्य सकलेश्वर विश्वमूर्ते कूटस्थ नित्य निखिलागम गीत कीर्ते वाराणसी पुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्व परया तदमोघशक्ते वाराणसी पुरपते कुरु सुप्रभातम् सूनुः समस्त जन विघ्न विनाश दक्षो भार्यान्नदान निरता विरतं जनेभ्यः यातः स्वयं च शिवकृत् सकलार्थिभाजां वाराणसी पुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषां बोधशिशुतुल्य धियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वाराणसी पुरपते कुरु सुप्रभातम् श्री पार्वती हृदय वल्लभ पंचवक्त्रा श्री नीलकंठ नृकपाल कलापमाला श्री विश्वनाथ मृदु पंकज मंजुपादा वाराणसी पुरपते कुरु सुप्रभातम् दुग्ध प्रवाह कमनीय तरंग भंगे पुण्य प्रवाह परिपावित भक्त संगे नित्यं तपस्वी जन सेवित पाद पद्मे गंगे शरण्य शिवदे कुरु सुप्रभातम् सानंदमानंद वने वसंतम् आनंदकंदम् हत पापवृंदम् वाराणसीनाथ मनाथनादम् श्री विश्वनाथम् शरणम् प्रपत्ये विश्वेशं माधवं दुंडिं दंडपाणिं च भैरवं वंदे काशीं गुहां गंगां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गंगोर्मि संगति शुभैः परिभूषितोऽब्जैः श्रीदुंडि भैरव मुखैः सहितार्णपूर्णा माता च वाञ्च तिमुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुनान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वाराणसी स्थित गजानन दुंडि राजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे
मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषाम्बरैश्च आवर्ज यस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दि गणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणी कुण्डलैककणिका विष्णोत्तपो दीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवभिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारिशिराश्चारी पापहारी पुनातु मां विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्छादिनागच्छवी श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिल गुरुदेयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगगतः कुरु सप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्ध्या सृष्टिस्थितिप्रलयकारकदेवदेवा वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणासीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथभवभञ्जनदिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनतभक्तभयापहारा वाराणासीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसानगभूषयामि वाराणासीपुरपते कुरु सुप्रभातम् काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलाप अस्याखिलस्य जगतः न चराचरस्य वाराणासीपुरपते कुरु सुप्रभातम् गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणासीपुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्यगनानखारे
मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणसीपुरपते कुरु सुप्रभातम् सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरता विरतं जनेभ्यः यातः स्वयं च शिवकृत्सकलार्थिभाजां वाराणसीपुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वाराणसीपुरपते कुरु सुप्रभातम् श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वाराणसीपुरपते कुरु सुप्रभातम् दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गङ्गे शरण्यशिवदे कुरु सुप्रभातम् सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनादम् श्रीविश्वनाथं शरणं प्रपद्ये विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभुविश्वनाथो गङ्गोर्मिसङ्गतिशुभैः परिभूषितोब्जैः श्रीदुण्डिभैरवमुखैः सहितार्णपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुनान्तकारिः भानुः शशीभूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वाराणसीस्थितगजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यं श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारापरा सन्दानन्दिगणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणी कुण्डलैककणिका विष्णोत्तपोदीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवभिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला
जयति जय पताक काप्यसौ मोक्षलक्ष्म्याः गंगां वारि मनोहरी मुरारि चरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु मां विघ्नावास निवास कारण महागंडस्थलालंबितः सिंधूरारुण पुच्च चंद्रकिरण प्रच्चादि नागच्छवी श्री विघ्नेश्वर वल्लभो गिरिजाय सानंदमानंदितः स्मेरास्यस्तव दुंडिराज मुदितो देयात् सदा मंगलम् कंते यस्य लसत्करालगरलं गंगाजलं मस्तके वामांगे गिरिराजराजतनया जाया भवानी सती नंदिस्कंदगणाधिराजसहिता श्री विश्वनाथ प्रभुः काशी मंदिर संस्थितोखिल गुरु देयात् सदा मंगलम् श्री विश्वनाथ करुणामृत पूर्ण सिंधो सीतां शुकंड समलंकृत भव्य चूड़ा उत्तिष्ठ विश्वजन मंगल साधनाय नित्यं स्वर्वगगतः कुरु सप्रभातम् श्री विश्वनाथ करुणामृत पूर्ण सिंधो सीतां शुकंड समलंकृत भव्य चूड़ा उत्तिष्ठ विश्वजन मंगल साधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्री विश्वनाथ वृषभध्वज विश्ववंध्या सृष्टिस्थिति प्रलयकारक देवदेवा वाचामगोचर महर्षि सुताद्रि पद्मा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ भवभंजन दिव्य भावा गंगाधरा प्रमथ वंदित सुंदरांगा नागेन्द्रहारनत भक्त भयापहारा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ तव पादयुगम नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसानगभूषयामि वाराणसी पुरपते कुरु सुप्रभातम् काशी निवास मुनि सेवित पाद पद्मा गंगा जलौघ परिषिक्त जटाकलाप अस्याखिलस्य जगतः न चराचरस्या वाराणसी पुरपते कुरु सुप्रभातम् गंगाधराद्रितनया प्रिय शांतमूर्ते वेदांत वेद्य सकलेश्वर विश्वमूर्ते कूटस्थ नित्य निखिलागम गीत कीर्ते वाराणसी पुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्व परया तदमोघशक्ते वाराणसी पुरपते कुरु सुप्रभातम् सूनुः समस्त जन विघ्न विनाश दक्षो भार्यान्नदान निरता विरतं जनेभ्यः यातः स्वयं च शिवकृत् सकलार्थि भाजाम् वाराणसी पुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषां बोध शिशुतुल्य धियां नराणां श्रीकंठकंठ द्रुतपन्नग नीलकंठा सोत्कंठ भक्त निवहोपतिपोपकंठा भस्मांगराग परिशोभित सर्वदेहा वाराणसी पुरपते कुरु सुप्रभातम् श्री पार्वती हृदय वल्लभ पंचवक्त्रा श्री नीलकंठ नृकपाल कलापमाला
శ్రీ విశ్వనాథ మృదు పంకజ మంజుపాద వారణాసీపురపతే కురు సుప్రభాతం దుగ్ధ ప్రవాహకమనీయ తరంగభంగే పుణ్య ప్రవాహ పరిపావిత భక్త సంగే నిత్యం తపస్వి జన సేవిత పాద పద్మే గంగే శరణ్య శివదే కురు సుప్రభాతం సానందమానందవనే వసంతం ఆనందకందం హత పాపవృందం వారణాసీనాథమనాథనాథం శ్రీ విశ్వనాథం శరణం ప్రపత్యే విశ్వేశం మాధవం దుండిం దండపాణిం చ భైరవం వందే కాశీం గుహాం గంగాం భవానీ మణికార్ణికం ఉత్తిష్ట కాశీ భగవాన్ ప్రభు విశ్వనాథో గంగోర్మి సంగతి శుభైః పరిభూషితోబ్జైః శ్రీదుండి భైరవ ముఖైః సహితార్ణపూర్ణా మాతా చ వాంచతి ముదా తవ సుప్రభాతం బ్రహ్మా మురారి స్త్రిపునాంతకారిః భానుః శశీ భూమిసుతో బుధశ్చ గురుశ్చ శుక్రః శని రాహుః కేతవః కూర్వంతు సర్వే భువి సుప్రభాతం వారణాసీ స్థిత గజానన దుండి రాజా తాపత్రయాపహరణే ప్రదితా ప్రభావా ఆనందకందలకుల ప్రసవైక భూమే నిత్యం సమస్త జగతః కురు సుప్రభాతం బ్రహ్మద్రవోపమిత గాంగపయః పవాహైః పుణ్యైః సదైవ పరిచుంబిత పాద పద్మే మధ్యైకిలామరగణైః పరిసేవ్యమానే శ్రీకాశికే కురు సదా భువి సుప్రభాతం ప్రత్నైరసంఖ్యమఠమందిరతీర్థకుండా ప్రాసాదఘట్టనివహైః విదూషాం వరైశ్చ ఆవర్జయస్య కిల విశ్వమనాంసి నిత్యం శ్రీకాశికే కురు సదా భువి సుప్రభాతం వాంఛంతి నాస్త సమయే శరణం భవత్యాః హే కోటి కోటి జన ముక్తి విధాన దక్షే శ్రీకాశికే కురు సదా భువి సుప్రభాతం తీర్థానాం ప్రవరా మనోరథకరీ సంసార పారాపరా సందానంది గణేశ్వరైరుపహితా దైవైరశైః స్తుతా యా శంభోర్మణీ కుండలైక కణికా విష్ణోత్తపో దీర్ఘికా సేయం శ్రీమణికర్ణికా భగవతీ దేయాత్ సదా మంగళం అభినవభిసవల్లీ పాదపద్మస్య విష్ణోః మదనమథన మైల్మేర్యామాలతీ పుష్పమాలా జయతి జయ పతాక కాప్యసౌ మోక్షలక్ష్మ్యాః గంగాం వారి మనోహరీ మురారి చరణచ్యుతాం త్రిపురారి శిరాశ్చారీ పాపహారీ పునాతు మాం విఘ్నావాస నివాస కారణ మహాగండస్థలాలంబితః సింధూరారుణ పుచ్చ చంద్రకిరణ ప్రచ్చాది నాగచ్చవీ శ్రీ విఘ్నేశ్వర వల్లభో గిరిజాయ సానందమానందితః స్మేరాస్యస్తవ దుండిరాజ ముదితో దేయాత్ సదా మంగళం కంఠేయస్య లసత్కరాలగరలం గంగాజలం మస్తకే వామాంగే గిరిరాజరాజతనయా జాయా భవానీ సతీ నందిస్కందగణాధిరాజసహిత శ్రీ విశ్వనాథ ప్రభుః కాశీమందిర సంస్థితోఖిల గురు దేయాత్ సదా మంగళం శ్రీ విశ్వనాథ కరుణామృత పూర్ణ సింధో సీతాంశుకండ సమలంకృత భవ్యచూడా
उत्तिष्ठ विश्वजन मंगल साधनाय नित्यं स्वर्वगगतः कुरु सप्रभातम् श्री विश्वनाथ करुणामृत पूर्ण सिंधो सीतां शुकंड समलंकृत भव्य चूड़ा उत्तिष्ठ विश्वजन मंगल साधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्री विश्वनाथ वृषभध्वज विश्ववंध्या सृष्टिस्थिति प्रलयकारक देवदेवा वाचामगोचर महर्षि सुताद्रि पद्मा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ भवभंजन दिव्य भावा गंगाधरा प्रमथ वंदित सुंदरांगा नागेन्द्रहारनत भक्त भयापहारा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ तव पादयुगम नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसी पुरपते कुरु सुप्रभातम् काशी निवास मुनि सेवित पाद पद्मा गंगा जलौघ परिशिक्त जटाकलाप अस्याखिलस्य जगतः न चराचरस्या वाराणसी पुरपते कुरु सुप्रभातम् गंगाधराद्रितनया प्रिय शांतमूर्ते वेदांत वेद्य सकलेश्वर विश्वमूर्ते कूटस्थ नित्य निखिलागम गीत कीर्ते वाराणसी पुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्व परया तदमोघशक्ते वाराणसी पुरपते कुरु सुप्रभातम् सूनुः समस्त जन विघ्न विनाश दक्षो भार्यान्नदान निरता विरतं जनेभ्यः यातः स्वयं च शिवकृत् सकलार्थि भाजाम् वाराणसी पुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषाम बोध शिशुतुल्य धियां नराणाम् श्रीकंठकंठ द्रुतपन्नग नीलकंठा सोत्कंठ भक्त निवहोपतिपोपकंठा भस्मांगराग परिशोभित सर्वदेहा वाराणसी पुरपते कुरु सुप्रभातम् श्री पार्वती हृदय वल्लभ पंचवक्त्रा श्री नीलकंठ नृकपाल कलापमाला श्री विश्वनाथ मृदु पंकज मंजुपादा वाराणसी पुरपते कुरु सुप्रभातम् दुग्ध प्रवाह कमनीय तरंग भंगे पुण्य प्रवाह परिपावित भक्त संगे नित्यं तपस्वी जन सेवित पाद पद्मे गंगे शरण्य शिवदे कुरु सुप्रभातम् सानंदमानंद वने वसंतम आनंदकंदम हत पापवृंदम वाराणसीनाथमनाथनादम श्री विश्वनाथम शरणम प्रपत्ये विश्वेशम माधवम दुंडिम दंडपाणिम च भैरवम वंदे काशीं गुहां गंगां भवानीं मणिकार्णिकम् उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गंगोर्मि संगति शुभैः परिभूषितोऽब्जैः श्रीदुंडि भैरव मुखैः सहितार्णपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम्।
ब्रह्मा मुरारिस्त्रिपुनान्तकारी भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वाराणसी स्थित गजानन दुंडी राजा तापत्रयापहरणे प्रदिता प्रभावा आनंदकंदलकुलप्रसवैकभूमे नित्यं समस्त जगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमित गांगपयः पवाहैः पुण्यैः सदैव परिचुंबित पादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसंख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसारपारा परा सन्दानन्दि गणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणी कुण्डलैककणिका विष्णोत्तपो दीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवभिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारिशिराश्चारी पापहारी पुनातु मां विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुज्जचन्द्रकिरणप्रच्छादिनागच्छवी श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिल गुरुदेयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगगतः कुरु सप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्ध्या सृष्टिस्थितिप्रलयकारकदेवदेवा वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथभवभञ्जनदिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनतभक्तभयापहारा वाराणसीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि
वाराणसीपुरपते कुरु सुप्रभातम्। काशी निवास मुनि सेवित पाद पद्मा गंगा जलौघ परिषिक्त जटाकलाप अस्याखिलस्य जगतः न चराचरस्य वाराणसीपुरपते कुरु सुप्रभातम्। गंगाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्य सकलेश्वर विश्वमूर्ते कूटस्थ नित्य निखिलागम गीत कीर्ते वाराणसीपुरपते कुरु सुप्रभातम्। विश्वं समस्तमिदमत्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणसीपुरपते कुरु सुप्रभातम्। सूनुः समस्तजन विघ्न विनाश दक्षो भार्यान्नदान निरता विरतं जनेभ्यः यातः स्वयं च शिवकृत् सकलार्थिभाजां वाराणसीपुरपते कुरु सुप्रभातम्। ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषामबोधशिशुतुल्यधियां नराणां श्रीकण्ठकण्ठद्रुतपन्नगनीलकण्ठा सोत्कण्ठभक्तनिवहोपतिपोपकण्ठा भस्माङ्गरागपरिशोभितसर्वदेहा वाराणसीपुरपते कुरु सुप्रभातम्। श्रीपार्वतीहृदयवल्लभपञ्चवक्त्रा श्रीनीलकण्ठनृकपालकलापमाला श्रीविश्वनाथमृदुपङ्कजमञ्जुपादा वाराणसीपुरपते कुरु सुप्रभातम्। दुग्धप्रवाहकमनीयतरङ्गभङ्गे पुण्यप्रवाहपरिपावितभक्तसङ्गे नित्यं तपस्विजनसेवितपादपद्मे गंगे शरण्यशिवदे कुरु सुप्रभातम्। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनादं श्रीविश्वनाथं शरणं प्रपद्ये। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानीं मणिकार्णिकम्। उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गंगोर्मि संगति शुभैः परिभूषितोब्जैः श्रीदुण्डि भैरव मुखैः सहितार्णपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम्। ब्रह्मा मुरारिस्त्रिपुनान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम्। वाराणसीस्थित गजाननदुण्डिराजा तापत्रयापहरणे प्रदिता प्रभावा आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्तजगतः कुरु सुप्रभातम्। ब्रह्मद्रवोपमितगाङ्गपयः पवाहैः पुण्यैः सदैव परिचुम्बितपादपद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। प्रत्नैरसङ्ख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यं श्रीकाशिके कुरु सदा भुवि सुप्रभातम्।
वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटि कोटि जन मुक्ति विधान दक्षे श्री काशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसार पारा परा सन्दानन्दि गणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणी कुण्डलैककणिका विष्णोत्तपो दीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवभिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गङ्गां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु मां विघ्नावासनिवासकारणमहागण्डस्थलालम्बितः सिन्धूरारुणपुच्छचन्द्रकिरणप्रच्छादिनागच्छवी श्रीविघ्नेश्वरवल्लभो गिरिजाय सानन्दमानन्दितः स्मेरास्यस्तव दुण्डिराजमुदितो देयात् सदा मङ्गलम् कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्रीविश्वनाथप्रभुः काशीमन्दिरसंस्थितोऽखिल गुरु देयात् सदा मङ्गलम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं स्वर्वगगतः कुरु सप्रभातम् श्रीविश्वनाथकरुणामृतपूर्णसिन्धो सीतांशुकण्डसमलङ्कृतभव्यचूडा उत्तिष्ठ विश्वजनमङ्गलसाधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्रीविश्वनाथवृषभध्वज विश्ववन्ध्या सृष्टिस्थितिप्रलयकारकदेवदेव वाचामगोचरमहर्षिसुताद्रिपद्मा वाराणासीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथभवभञ्जनदिव्यभावा गङ्गाधरा प्रमथवन्दितसुन्दराङ्गा नागेन्द्रहारनतभक्तभयापहारा वाराणासीपुरपते कुरु सुप्रभातम् श्रीविश्वनाथ तव पादयुगं नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसानगभूषयामि वाराणासीपुरपते कुरु सुप्रभातम् काशीनिवासमुनिसेवितपादपद्मा गङ्गाजलौघपरिषिक्तजटाकलाप अस्याखिलस्य जगतः न चराचरस्य वाराणासीपुरपते कुरु सुप्रभातम् गङ्गाधराद्रितनया प्रियशान्तमूर्ते वेदान्तवेद्यसकलेश्वर विश्वमूर्ते कूटस्थनित्यनिखिलागमगीतकीर्ते वाराणासीपुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्यगणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्वपरया तदमोघशक्ते वाराणासीपुरपते कुरु सुप्रभातम् सूनुः समस्तजनविघ्नविनाशदक्षो भार्यान्नदाननिरता विरतं जनेभ्यः यातः स्वयं च शिवकृत्सकलार्थिभाजां
वाराणसी पुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषाम बोध शिशुतुल्य धियां नराणां श्रीकंठकंठ द्रुतपन्नग नीलकंठा सोत्कंठ भक्त निवहोपति पोपकंठा भस्मांगराग परिशोभित सर्वदेहा वाराणसी पुरपते कुरु सुप्रभातम् श्री पार्वती हृदय वल्लभ पंचवक्त्रा श्री नीलकंठ नृकपाल कलापमाला श्री विश्वनाथ मृदुपंकज मंजुपादा वाराणसी पुरपते कुरु सुप्रभातम् दुग्ध प्रवाहक मनीय तरंग भंगे पुण्य प्रवाह परिपावित भक्त संगे नित्यं तपस्वी जन सेवित पाद पद्मे गंगे शरण्य शिवदे कुरु सुप्रभातम् सानंदमानंद वने वसंतम् आनंदकंदम हत पाप वृंदम् वाराणसीनाथ मनाथ नादम् श्री विश्वनाथम शरणं प्रपत्ये विश्वेशं माधवं दुंडिं दंडपाणिं च भैरवं वंदे काशीं गुहां गंगां भवानीं मणिकार्णिकं उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गंगोर्मि संगति शुभैः परिभूषितोब्जैः श्रीदुंडि भैरव मुखैः सहितार्णपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम् ब्रह्मा मुरारिस्त्रिपुनान्तकारिः भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम् वाराणसी स्थित गजानन दुंडि राजा तापत्रयापहरणे प्रदिता प्रभावा आनंदकंदलकुल प्रसवैक भूमे नित्यं समस्त जगतः कुरु सुप्रभातम् ब्रह्मद्रवोपमित गांगपयः पवाहैः पुण्यैः सदैव परिचुंबित पाद पद्मे मध्यैकिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम् प्रत्नैरसंख्यमठमन्दिरतीर्थकुण्डा प्रासादघट्टनिवहैः विदुषां वरैश्च आवर्जयस्य किल विश्वमनांसि नित्यं श्रीकाशिके कुरु सदा भुवि सुप्रभातम् वाञ्छन्ति नास्तसमये शरणं भवत्याः हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम् तीर्थानां प्रवरा मनोरथकरी संसार पारा परा सन्दानन्दि गणेश्वरैरुपहिता दैवैरशैः स्तुता या शम्भोर्मणी कुण्डलैककणिका विष्णोत्तपो दीर्घिका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मङ्गलम् अभिनवभिसवल्ली पादपद्मस्य विष्णोः मदनमथनमैल्मेर्या मालती पुष्पमाला जयति जयपताककाप्यसौ मोक्षलक्ष्म्याः गंगां वारि मनोहरी मुरारिचरणच्युतां त्रिपुरारि शिराश्चारी पापहारी पुनातु मां विघ्नावास निवास कारण महागंडस्थलालंबितः सिंधूरारुण पुच्च चंद्रकिरण प्रच्छादि नागच्छवी
श्री विघ्नेश्वर वल्लभो गिरिजाय सानंदमानंदितः स्मेरास्यस्तव दुंडिराज मुदितो देयात् सदा मंगलम् कंते यस्य लसत्करालगरलं गंगाजलं मस्तके वामांगे गिरिराजराजतनया जाया भवानी सती नंदिस्कंदगणाधिराजसहिता श्री विश्वनाथ प्रभुः काशी मंदिर संस्थितोखिल गुरु देयात् सदा मंगलम् श्री विश्वनाथ करुणामृत पूर्ण सिंधो सीतांशुकंड समलंकृत भव्य चूड़ा उत्तिष्ठ विश्वजन मंगल साधनाय नित्यं स्वर्वगगतः कुरु सप्रभातम् श्री विश्वनाथ करुणामृत पूर्ण सिंधो सीतांशुकंड समलंकृत भव्य चूड़ा उत्तिष्ठ विश्वजन मंगल साधनाय नित्यं सर्वजगतः कुरु सुप्रभातम् श्री विश्वनाथ वृषभध्वज विश्ववंध्या सृष्टिस्थिति प्रलयकारक देवदेवा वाचामगोचर महर्षि सुताद्रि पद्मा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ भवभंजन दिव्य भावा गंगाधरा प्रमथ वंदित सुंदरांगा नागेन्द्रहारनत भक्त भयापहारा वाराणसी पुरपते कुरु सुप्रभातम् श्री विश्वनाथ तव पादयुगम नमामि नित्यं तवैव शिवनाम हृदा स्मरामि वाचं तवैव यशसा नगभूषयामि वाराणसी पुरपते कुरु सुप्रभातम् काशी निवास मुनि सेवित पाद पद्मा गंगा जलौघ परिषिक्त जटाकलाप अस्याखिलस्य जगतः न चराचरस्या वाराणसी पुरपते कुरु सुप्रभातम् गंगाधराद्रितनया प्रिय शांतमूर्ते वेदांत वेद्य सकलेश्वर विश्वमूर्ते कूटस्थ नित्य निखिलागम गीत कीर्ते वाराणसी पुरपते कुरु सुप्रभातम् विश्वं समस्तमिदमत्य गणानखारे मोहात्मके निपतितं जडतामुपेतं भासा विभास्व परया तदमोघशक्ते वाराणसी पुरपते कुरु सुप्रभातम् सूनुः समस्त जन विघ्न विनाश दक्षो भार्यान्नदान निरता विरतं जनेभ्यः यातः स्वयं च शिवकृत् सकलार्थि भाजाम् वाराणसी पुरपते कुरु सुप्रभातम् ये नो समन्ति न जपन्ति न चामनन्ति नो वालवन्ति विलपन्ति निवेदयन्ति तेषां अबोध शिशुतुल्य धियां नराणाम् श्रीकंठकंठ द्रुतपन्नग नीलकंठा सोत्कंठ भक्त निवहोपतिपोपकंठा भस्मांगराग परिशोभित सर्वदेहा वाराणसी पुरपते कुरु सुप्रभातम् श्री पार्वती हृदय वल्लभ पंचवक्त्रा श्री नीलकंठ नृकपाल कलापमाला श्री विश्वनाथ मृदुपंकज मंजुपादा वाराणसी पुरपते कुरु सुप्रभातम् दुग्ध प्रवाह कमनीय तरंग भंगे पुण्य प्रवाह परिपावित भक्त संगे नित्यं तपस्वी जन सेवित पाद पद्मे गंगे शरण्य शिवदे कुरु सुप्रभातम् सानंदमानंद वने वसंतम
आनंदकंदम हत पापवृंदम वाराणसीनाथमनाथ नादम श्री विश्वनाथम शरणं प्रपत्ये।